शुक्लां वरधरं विष्णुं शशिवर्णं चतुर्भुजम् प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये व्यासं वसिष्ठनप्तारं शक्तेः पौत्रमकल्मषम् पराशरात्मजं वन्दे शुकतातं तपोनिधिम् व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः विकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे, यस्य स्मरणमात्रेण जन्म संसार बन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभ विष्णवे ॐ नमो विष्णवे प्रभ विष्णवे श्री वैशम्पाय न उवाच श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवम् पुनरेवाभ्यभाषत युधिष्ठिर उवाच किमेकम् दैव लोके किम् वाप्येकम् परायणम् स्तुवन्तः कङ्कमत्यन्त प्राप्नुयुर्माण शुभम् को धर्मः सर्वधर्माणाम् भवतः परमो मतः किञ्जपन्मुच्य रे जन्तुर्जन्म संसार बन्धनात् श्रीभीष्मो उवाच जगत् प्रभुम् देवदेव वनन्तम् पुरुषोत्तमम् स्तुवन् नाम सहस्रेण पुरुषः स ततोत्थितः त्वमेव नित्यम् भक्त्या पुरुषमव्ययम् ध्यायन् स्तुवन् नमस्यञ्च यजमानस्तमेव च अनादिनिधनम् विष्णुम् सर्वलोकमहेश्वरम् लोकाध्यक्षम् स्तुवन् नित्यम् सर्व भवेत् ब्रह्मण्यम् सर्वधर्मज्ञम् लोकानाम् कीर्तिवर्धनम् लोकनाथम् महद्भूतम् सर्वभूत भवद्भवम् एष मे सर्वधर्माणाम् धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरी काक्षं सदा परमं यो महत् परमं महत्तपः परमं यो महद्ब्रह्म परमं व्यः परायणम् पवित्राणाम् पवित्रम् यो मङ्गलानाम् च मङ्गलम् दैवतम् च भूतानाम् यो व्यक् यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयम् यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रम् मे शृणु पाप यानि नामानि गौण्णानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूते ऋषिर्नाम्नाम् सहस्रस्य वेदव्यासो महामुनिः तथा देवो भगवान् देवकी सुतः अमृतां शुद्भवो बीजम् शक्तिर्देव की तस्य शान्त्यर्थे विनियुज्यते विष्णुम् जिष्णुम् महाविष्णुम् प्रभु विष्णुम् महेश्वरम् अनेकरूप दैत्यान्तम् नमामि पुरुषोत्तमम् अस्य श्रीविष्णोर्दिव्यसहस्र नाम स्तोत्र महामन्त्रस्य श्री, महा श्री भगवान् ऋषिः अनुष्टु छन्दः श्रीमहाविष्णु परमात्मा श्रीमन्नारायणो देवता अमृतां शुद्भवो भानुरिति बीजम् देव की नन्दन श्रेष्ठेति शक्तिः उद्भवः क्षोभणो देव इति परमो मन्त्रः शङ्ख की चक्रीति कीलकम् शार्ङ्गधन्वा धन्वा गदाधर इत्यस्त्रम् रथाङ्गपाणिरक्षोभ्य इति नेत्रम् त्रिसामासामधः सामेति कवचम् आनन्दम् परब्रह्मेति योनिः ऋतुः सुदर्शनकार इति दिग्बन्धः श्री विश्वरूप इति ध्यानम् श्री महाविष्णु प्रीत्यर्थे जपे विनियोगः ज्ञानम् क्षीरोत् प्रदेशे विलसत् सैकते मौक्तिकानाम् माला तृप्ता सरस्थ स्फटिक मणि निभैर्मौक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरदभ्रैरुपरि विरचितैर्मुक्त पीयूष वर्षैः आनन्दीन पुनीयादरिनैन गदा शङ्ख पाणिन्मुकुन्दः भूःपादौ यस्य नाभिर्वीरसुरनीलश्चन्द्र सूर्यौ च नेत्रे कर्णावाशाशिरोद्यौर्मुखमपि दहनो यस्य वास्तेऽयमब्धिः अन्तस्थम् यस्य विश्वम् सुरनरखग गो भोगि गन्धर्व दैत्यैः चित्रम् रं रम्यते तम् त्रिभुवन वपुषुम् विष्णुमीशम् नमामि ॐ नमो भगवते वासुदेवाय शान्तारं भुजगशयनं शयनं पद्मनाभं सुरेश विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गम् लक्ष्मीकान्तं कमलनयनं योगि हृध्यानगम्यं वन्दे विष्णुं भव भयहरं सर्वलोकैकनाथम् मेघश्यामम् प्रीत कंशेय वासं श्रीवत्साङ्कम् कौस्तुभोद्भासिताङ्गम् पुण्योपेतम् पुण्डरीकाय विष्णुम् वन्दे सर्वलोकैकनाथम् नमः समस्त भूतानामादिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे सशङ्ख चक्रम् सकिरीट कुण्डलम् सपीत वस्त्रम् सरसि रुपेक्षणम् सहार वक्ष स्थल शोभि कौस्तुभम् नमामि विष्णुम् शिरसा चतुर्भुजम् छायायाम् पारि हेम सिंहासनोपरि आसीनमम्बुदश्याममायताक्षमलङ्कृतम् चन्द्राननम् चतुर्बाहुम् श्रीवत् वक्षसम् रुक्मिणी सत्यभामाभ्याम् ष्णुर्वशत्कारो ओ... भूतभव्य भवत्प्रभुः भूतृद्भूतभृद्भावो भूतात्मा भूतभवनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योग विदाम्नेत प्रधान पुरुषेश्वरः नारसिंहव पुश्रीमान् केशवः पुरुषोत्तमः सर्वः शर्व शिव सम्भवो भव नो प्रभव प्रभुरीश्वरः स्वयं भूष्यम्बुरादित्यपुष्कराक्षोमः स्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेश पद्मनाभो मर प्रभुः विश्वकर्मा मनुस्पष्टास्थविष्ठस्थविरो ध्रुवः अग्राह्य शाश्वत कृष्णो लोहिताक्ष प्रदर्दनः प्रभूतस्त्रित पवित्रम् मङ्गलम् परम् ईशान प्राणद प्राणो ज्येष्ठ श्रेष्ठ प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमीधन् विधाविक्रमक्रमः अनुत्तमो दुराधर्ष कृतज्ञकृतिरात्मवान् सुरेशः शरणम् विश्वरेतः प्रजा भवः अधः संवत्सरो व्यालप्रत्ययः सर्वदर्शनः अजत् सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः वृषात् अपि रमेयात्मा सर्वयोगविः वसुर्वसुमनाः सत्य समात्मा संविदः समः अमोघः पुण्डरीकाक्षो वृष कर्मा वृषाकृतिः रुद्रो बहुशिराभ्रुर्विश्वयो निःशुचिश्रवाः अमृत शाश्वतस्थानुर्वरारोहो महातवाः सर्वगः सर्वविद्वानुर्विश्वक्सेनोजनार्दनः वेदो वेद विरव्यङ्गो वेदाङ्गो वेद लोकाध्यक्ष सुराध्यक्ष धर्माध्यक्ष चतुरात्मा चतुर्व्यूह चतुर्दंष्ठ चतुर्भुज भ्राजिष्णुर्भोजनम भोक्ता सहिष्णुर्जगदा दिज अनघो विजय जेता विश्व निपुनर्वसु उपेन्द्रो वामन प्रांशु रमोघ शुचिर्जि अतीन्द्र संग्रह सर्गो धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्य वपुश्रीवा न आत्मा महादृधृत् महे मही भर्ता श्रीनिवासः सदं गतिः अनिरुद्ध सुरानन्दो गोविन्दो गोविदम्पतिः मरीचिद्दमनोऽहंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः अमृत्युः सर्वदृक्सिंहः सन्धाता सन्धि स्थिरः अजो दुर्मर्षण शास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुतमो धाम सत्यः सत्यपराक्रमः निमिषो निमिष वाचस्पतिरुदारधीः अग्रणी द्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृत्तात्मा संवृतः सम्प्रमर्दनः अधः संवर्त को भङ्गिरो धरणी धरः सुप्रसाद प्रसन्नात्मा विश्व धृक् सत्कर्ता सत्कृतस्साधु जन्धुर्नारायणो नरः असंख्येयो प्रमेयात्मा विशिष्ट शिष्टकृक्षुजिः सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदः सिद्धिसाधनः वृषा वृषभो विष्णुवृषभर्व वृषोधरः वर्धनो वर्धमानश्च विविक्त श्रुतिसागरः सुभुजो दुर्धरो वाग्नि महेन्द्रो वसुधो वसुः नैकरूपो बृहद्रूपश्युपि विष्टप्रकाशनः ओजस्तेजोद्युदि नरप्रकाशात्मा प्रतापनः वृद्धस्पष्टाक्षरो मन्त्रश्चन्द्रां शुर्भास्कर द्युतिः अमृतां शुद्धो सुरेश्वरः औषधम् जगतः सेतुः सत्य धर्म भवन्नाथ पवन पावनो नलः कामः कामकृत्कान्तः कामः कामप्रद प्रभुः युगादिकृद्युगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजित् इष्टो विशिष्टशिष्टेष्टश्चिखण्डी न भृषो क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युत प्रतिथप्राणप्राणदो वासवानुजः अपां निधिरधिष्ठानमप्रमत्त प्रतिष्ठितः स्कन्द स्कन्दधरो धुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादि पुरन्दरः अशोकस्तारणस्तार शूर शौरिर्जनेश्वरः अनुकूलश्च तावी पद्मनि भेक्षणः पद्मनाभो रविन्दाक्ष पद्मगर्भशरीरभृद् महर्धिर्धो वृद्धात्मा महाक्षोगरुडध्वजः अतुलशरभो भीमः समयज्ञो हि सर्वलक्षण लक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षरोहितो मार्गो हे दुर्दमोदरः महीधरो महाभागो उद्भवः क्षोभणो परमेश्वरः करणम् कारणम् कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परधिपरमस्पष्टस्तुष्टः पुष्टः शुभे रामो विरामो विरतो मार्गो नेयोनयोनयः वीरः शक्तिमताम् श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठ पुरुष प्राणप्राणद प्रणव पृतुः हिरण्यगर्भशत्रुघ्नो व्याप्तो वायुरथोऽक्षजः ऋतुः परमेष्ठी परिग्रहः उग्रसंगत्सरो दक्षो विश्रामो विश्व दक्षिणः विस्तारस्थावरस्थाणुप्रमाणं बीजमव्ययम् अर्थोऽर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णस्थविष्ठो भूर्धर्म यूपो महामघः नक्षत्रनेमिं नक्षत्रे क्षमः क्षामः समीहनः यज्ञैद्यो मे हिज्ञश्च क्रतुः सत्रम् सदाङ्गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुव्रतस्तु मुखस् सूक्ष्म सुघोषस् सुखरस्तु हृदि मनोहरो जितक्रोधो वीरबाहुविदारणः स्वापन स्ववशोऽव्यापीनैक आत्मा नैक कर्म कृद् वत्सरो वत्सरो वत्सी रोधनीश्वरः धर्म कुब्धर्म कृद्धर्मी सदसक्षरमक्षरम् अभिज्ञाता सहस्रांशुर्विधाता कृतलक्षणः नभस्तिरेंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देव उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कवीन्द्रो भूरि दक्षिणः सोमपो मृतपः सोमः पुरुत्पुरु सप्तमः विनयो जयः सत्यसन्धो दार्घः सत्त्व दम्पतिः जीवो विनयिता साक्षी भून्दो विद विक्रमः अम्भो निधिरनन्तात्मा महोदधिशयोकः अजो महार्घस्वाभाव्यो जिरामित्र प्रमोदनः आनन्दो नन्दनो नन्दः सत्य धर्मात्रिविक्रमः महषिकबिलाचार्यः कृतज्ञो मेदिनीपतिः त्रिपुरस्त्रि दशाध्यक्षो महाशृङ्गकृतान्तकृते महावराहो गोविन्द सुषेणः कनकङ्कनी दुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः मेधास्वाङ्गो जित कृष्णो दृढ सङ्कर्षणोच्युतः वरुणो वारुणो वृक्ष पुष्कराक्षो महामनाः भगवान् भर हनन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गति सप्तमः षण्खण्ड परशु दारुणो द्रमिण प्रदः दिवस्पृक् सर्वो वाचस्पतिरयो निजः तृसामासामगस्साम निर्वाणम् भेषजम् भिषज सन्न्यासकृच्छ निष्ठा शान्तिः परायणम् शिभोङ्गः शान्ति दश्रष्टा कुमुदकुवलेशयः गोहितो गोपोप्ता वृषभाक्षो वृषप्रियः अनिवर्ति निवृत्तात्मा संक्षेप कृत् शिवः श्रीवत्सवक्षा श्रीवास श्रीपतिः श्रीमताम्बरः श्रीर श्री श्रीनिवास श्रीनिधि श्रीनिभावरः श्रीधर श्रीकर श्रेयः श्रीमाल्लोकत्रयाश्रयः स्वक्ष स्वगशतानन्दो नन्दिर् विजितात्मा विधेयात्मा सत्कीर्तिच्छिन्न संशयः उदीर्णः सर्वतश्चक्षुरनीश शाश्वत स्थिरः भूषयो भूषणो भूतिर्विशोकशोकनाशनः अर्चुष्मारच्चित् कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथ प्रद्युम्नोमित कालनेमिनि वीरशौरीशूरजनेश्वरः त्रिलोकात्मा त्रिलोकेश केशवक्त्येशिहा हरिः कामदेवः कामपालः कामी कान्तकृतागमः अनिर्देश्य वपुर्विष्णुर्वीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्म कृद्ब्रह्म ब्रह्म ब्रह्म विवर्धनः ब्रह्म विब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मण महाकमो महाकर्मा महातेजामहोरगः महाकतुर्महायज्ञा महायज्ञो महाहविः स्तव्यस्तवस्तोत्रं स्तुतिस्तोतारणप्रियः पूर्णः पूरयिदा पुण्यपुण्यकीर्तिरनामयः मनोजवस्तीर्थघरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसु हविः सद्गतिः सत्कृतिः सत्ता सद्भूतिस्सत्परायणः शूरसेरो यदुः श्रेष्ठः सन्निवासः सुयामुनः भूता वासो वासुदेवः सर्वासु निलयो नलः दर्पः दर्पदो द्रुग् दुर्धरोधा पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तशतमूर्तिश्शताननः एको नैकस्स वक्र किं यत्तत्पदमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गली वीरः विषभः शून्यो घृता क्षीरचरश्चरः अमानीमानदो मान्यो लोकस्वामी स्वामी त्रिलोक धृति सुमेधा मेधयो धन्यः सत्यमेधा धरा धरा तेनो वृषो द्युतिधरः सर्वशत्रभृतं वरः प्रग्रहो निग्रहो व्यग्रो नैक शृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेद विवेकपात् समावत्तो निवृत्तात्मा दुर्जयो दुरधिक्रमः दुर्लभो दुर्गमो दुर्गो, दुर्गो दुरावासो दुरारिहा शुभाङ्गो लोकसारङ्गतन्तुस्तन्तु वर्धनः इन्द्र कर्मा महाकर्मा कृतकर्मा कर्मा कृतागमः उद्भव सुन्दरः सुन्दरो रत्ननाभस्सु लोचनः अर्को वाजसन शृङ्गी जयन्तः सर्वविद्य सुवर्णबिन्दु सर्ववागीश्वरेश्वरः महाह्रदो महागर्तो महाभूतो महानिधिः कुमुद कुन्द कुन्द पर्जन्यो निलः अमृताशोऽ वपुः सर्वज्ञः सर्वतोमुखः सुलभुमृत सिद्ध शत्रुजिच्छत्रुतापनः यग्रोधो दुम्बरोश्चाणूरान्ध्रिषूदनः सप्त जि खुस्सप्तैधा सप्तवाहनः अमूर्तिरन् घोचिन्त्यो भय अनुबृहत्कृश स्थूलो गुण निर्गुणो महान् अदृत स्वधृतस्वास्य प्राग्ं शोभंश वर्धनः धारभृत्कथितो योगी योगीशः सर्वकामदः आश्रमश्रमणः क्षामः सुवर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः अपराजितः सर्वसहो नियन्ता नियमो यमः त्विक सत्यः सत्य धर्मपरायणः अभिप्रायप्रिया ज्योतिः सुरुचिर्पुत भुग् विभुः रविर्विरोचनः सूर्यः सवितार विलोचनः अनन्तो हुत भुद्भोक्ता सुखदो नैकजोऽग्रजः अनिर्विण्णः सदामर्षि लोकाधिष्ठानमद्भुतः सनात् सनातनतमत्कपिल कपिरं स्वस्ति दस्वस्ति कृत्स्वस्ति स्वस्ति दक्षिणः आरोद्री चक्री विक्रम यूर्जितशासनः शब्दातिगच्छब्दसः शिशिरः शर्वरीकरः अक्रूरपेशलो दक्षो दक्षिणः क्षमिणं वरः विद्वोत्तमो वीतभयः पुण्यश्रवणकीर्तनः पुत्र रणो दुष्कृतिः पुण्यो दुष्वप्रदाशनः ीरः रक्षणः सन्तो जीवनवस्थितः अनन्तरूपोऽर्जितमन्युर्भयापहः चतुरश्रो गभीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूर्भुवो लक्ष्मी सुवीरो रुकिरङ्गदः जननो जन जन्मादिर्भीमो भीम पराक्रमः धाता पुष्पहास प्रजागरः ऊर्ध्वर सत्वथाचार प्राणरप्रणवप्रणः प्रमाणम् प्राणनिलय प्राणभृत् प्राणजीवनः तत्त्वम् तत्त्व विदेकात्मा जन्म मृत्युजरातिगः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्ञा यज्ञाङ्गो यज्ञवाहनः यज्ञभृद्यज्ञ कृज्ञसाधनः यज्ञान्तकृत्यज्ञदुह्यमानमन्नाद च आत्मयो यः जातो वैखानः सामगायनः देवकी नन्दन स्रष्टाक्षिति शप्पापनाशनः शङ्ख बृन्नन्दकी गदाधरः रक्षोभ्यः सर्वप्रहरणायुधः वनमाली गरीशाङ्गी शङ्खी चक्री च नन्दकी श्रीमान् नारायणो विष्णुर्वासुदेवोऽभिरक्षतु वनमाली गरीशाङ्गी शङ्खी चक्री च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु वनमाली गरीशाङ्गी शङ्खी चक्री च नन्दकी श्रीमान् नारायणो विष्णुर्वासुदेवोऽभिरक्षतु इतीदम् कीर्तनी केशवस्य महात्मनः नाम्नाम् सहस्रम् दिव्यानाम् प्रकीर्तितम् य इदम् शृणुयान् नित्यम् यश्चापि परिकीर्तयेत् न शुभम् प्राप्नुयात् किञ्चित् सोमुत्रेह च मानवः वेदान्त गोब्राह्मणस्य क्षत्रियो विजयी भवेत् वैश्यो धन समृद्ध सुखमवाप्नुयात् धर्मार्थी प्राप्नुयात् धर्ममर्थार्थी चार्थमाप्नुयात् कामानवाप्नुयात् कामी प्रजार्थी चाप्नुयात् मया भक्तिमान्यः सदोक्थाय शुचिस्तद्गतमानसः सहस्रं वासुदेवस्य नाम्नामे तत्र कीर्तयेत् यश प्राप्नोति विपुलम् याति प्राधान्यमेव च अचलां श्रियमाप्नोति श्रेयः प्राप्नोत्यनुत्तमम् न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति भवत्य रोगोद्युगिमान् बलरूपगुणाम्बितः रोगार्तो मुच्यते रोगाद्बद्धो मुच्येत बन्धनात् भयान्मुच्येत भीतस्तु मुच्येतापन्नः आपनः दुर्गाण्यतित पुरुष पुरुषोत्तमम् सुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः वासुदेवाश्रयो मर्त्यो वासुदेव परायणः सर्वपापविशुद्धात्मा यातिर्ब्रह्म सनातनम् न वासुदेव भक्तानाम शुभं विद्यते क्वचित् जन्म मृत्युजरा भयम् नैवोपजायते इमस्तवमधीयानः श्रद्धा भक्तिसमन्वितः युज्येतात्मसुख क्षान्ति श्रीधृति कीर्तिभिः न क्रोधो न च मात्सर्यम् न लोभो न शुभा भवन्ति कृतवृण्याम् भक्तानां पुरुषोत्तमे द्यौसुत खं दिशो भूर्महो दधिः वासुदेवस्य वीर्येण विधुधानि महात्मनः ससुरासुर गन्धर्वम् सयक्षोरग जगत्पशे वर्ततेदम् कृष्णस्य स इन्द्रियाणि मनो बुद्धिः सत्त्वम् तेजो बलम् धृतिः वासुदेवात्मकान्याहुः क्षेत्रम् क्षेत्रज्ञ एव च सर्वागमानामाचार प्रथमम् परिकल्पते आचार धर्मो धर्मस्य प्रभुरच्युतः ऋषयपितरो देवा महाभूतानि धातवः जङ्गमा जङ्गमम् चेदम् जगन्नारायणोद्भवम् योगो ज्ञानम् तथा साङ्ख्यम् विद्या शिल्पादिकर्म च वेदाशास्त्राणि विज्ञानमेतत् सर्वम् जनार्दनात् एको विष्णुर्मधद्भूतम् पृथग्भूतान्यनेकषः स्त्री लोकान् व्याप्यभूतात्मा भुङ्क्ते स्तवम् भगवतो विष्णो व्यासेन कीर्तितम्

भगवानुवाच यो मां नाम सहस्रेण स्तोतुमिच्छति पाण्डवा सोऽहमेकेन श्लोकेन स्तुत एव न संशयः स्तुत एव न संशयोन्नम इति व्यासवाच वासनाद् वासितम् भुवनत्रयम् सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तु ते वासुदेव नमोऽस्तुतवोन्नम इति पार्वत्युवाच केनोपायेन लघुना विष्णोर्नाम सहस्रकम् पठ्यते पण्डितैर्नित्यं श्रोतुमिच्छाम्यहं प्रभो ईश्वरो वाच श्रीराम राम, राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम राम, राम रामेति रमे रामे मनोरमे सहस्रनाम दत्तुल्यं राम नाम वरानने श्रीराम राम रामे रमे रामे मनोरमे सहस्रनाम दत्तुल्यं राम नाम वरानने राम नाम वरान नमो नम ब्रह्मोवाच नमोऽस्त्वनन्ताय सहस्रमूर्तये सहस्र पादाक्षि सहस्रनामने पुरुषाय शाश्वते सहस्रकोटि युगधारिणे नमः सहस्रकोटि युगधारिणे नमः ओम नमः इति संजय वाच यत्र योगेश्वर कृष्णो यत्र पार्थो धनुर्धरः तत्र श्री विजयो भूतिर्ध्रुवा नीतिर्मतिर्ममा श्री भगवान् वाचा अनन्याश्चिन्तयन्तो माये ये जलापयुपासते तेषां नित्याभियुक्तानां योगक्षेमम् अहाम्यहम् परित्राणाय साधूनाम् विलाशाय च दुष्कृतम् धर्म सम्भवामि युगे युगे आर्ता विषण्णाश्च शिथिलाश्च भीता च व्याधिषु सङ्कीर्त्य नारायण शब्द मात्रम् विमुक्त दुःखाः सुखिनो भवन्तु कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलम् परस्मै नारायणाय समर्पयामि